नमः। ॐ श्रीपरमात्मने नमः। अथ चतुर्थोऽध्यायः श्रीमद्भगवद्गीता। अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच। इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरुच्वाहवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं स राजर्षयो विदुः सकाले नेह महता योगो नष्टः परं तप। स एवायं मया तेभ्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यं चेददुत्तमम्। अर्जुन उवाच। अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच। बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परं तप। योऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यं एवं यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो बहवो ज्ञानतपसा पूता मद्भावमागताः गताः। ये यथा मां प्रपद्यन्ते तांस्तदैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके स्थिर्भवति कर्मजा। चादुर्वर्ण्यं मया सृष्टं गुणकर्म विभागसः। तस्य कर्तारमभिमां विद्यकर्तारमव्ययं। न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति मायोऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तप्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मबलफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टः द्वन्द्वतीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। गजसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः। यज्ञायाचरधः कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्महविर्हि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेनं गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे यज्ञं योगिनः पर्युपासते। ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति। श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्यः नन्ये इन्द्रियाग्निषु जुह्वति। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्याया ज्ञानयज्ञाश्च यतयः समसितं व्रताः। अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानाहदी रुद्ध्वा प्राणायामपरायणाः। अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनम्। नायल्लोकोऽस्य यज्ञस्य कुतोऽन्यः कुरु सत्तम। एवं बहुविधा यज्ञाः ये वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् ये वै ज्ञात्वा विमोच्यसे। श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञः परं तप। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। यज्ञात्वा न पुनर्मोहं ये वै यास्यसि पाण्डव। येन भूतान्यशेषेण त्रक्ष्यस्यात्मान्यथो मयि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतमः। सर्वं ज्ञानप्लवेनैव वृजिनं सन्दरिष्यसि। यथैतांसि समिद्धोऽग्निः भस्मासात् कुरुतेऽर्जुन। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानलब्धा परां शान्तिम् अचिरेणाधिगच्छति। अज्ञश्चाश्रद्दधानश्च संशयात्मा विनश्यति। नायल्लोकोऽस्ति न परः न सुखं संशयात्मनः। योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। तस्मादज्ञानसम्भूतं हृत्सञ्ज्ञानासिनात्मनः। चित्वैरं संशययोगम् अतिष्ठोतिष्ठ भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसंन्यासयोगो नाम चतुर्थोऽध्यायः। ॐ अथ पञ्चमोऽध्यायः कर्मसंन्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि। यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विविन्दते फलम्। यत् प्राप्यते स्थानं तद्योगैरभिगम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाभागो दुःखमाप्तुमयोगतः। योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा विजितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जुह्रन् हस्नन् गच्छन् स्वपन् स्वसन् स्वशन् शुशन् स्वच्छन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फलेन शक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखावशी। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। न कर्तृत्वं न कर्माणि न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। न दत्ते कस्यचित् पापं न चैव सुकृतौ विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानं येषा नाशितमात्मनः। तेषामादित्यवज्ञानं प्रकाशयति तत्परम्। तद्बुद्धयस्तदात्मानं तन्निष्ठास्तत्परायणाः। गच्छन्त्यं पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पण्डिताः समदर्शिनः। इहैव तेजितसर्गः येषां साम्ये स्थितं मनः। निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। न ब्रह्मेष्ये प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं। स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मनिस्थितः। बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते। ये हि संस्पर्शजा भोगा दुःखायोनय एव ते। आद्यन्तवन्तः कौन्तेय न तेषु परमते बुधः। शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात्। कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्म निर्वाणं ऋषयः क्षीण कल्मषाः। छिन्नद्वैधा यदात्मानः सर्वभूतहिते रताः। कामक्रोधवियुक्तानां यदीनायत चेतसाम् अभितो ब्रह्म निर्वाणं वर्तते विधिनतात्मनाम्। स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः। प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ। यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः। विगधेच्छाभयभयक्रोधः यः सदा मुक्त एव सः। भोक्तारयज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स संन्यासी च योगी च न निरग्निर्न चाक्रियः। यं सन्न्याससमिधि प्राहुः योगं तं विद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन। आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते। योगारूढस्य तस्यैव समः कारणमुच्यते। यदा हिब्धेन्द्रियार्थेषु न कर्म स्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तथोच्यते। उद्धरेदात्मानात्मानं नात्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त युज्युच्यते योगी समलोष्टाश्मकाञ्चनः। सुहृन्मित्रायुधासीनमध्यस्तद्वेष बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। यो हि युज्ञित सततं योगी युज्ञीत सततम् आत्मानं रगसि स्थितः। एकाकीयत चित्तात्मा निराशीरपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः। नात्युच्छ्रितं चैलाजिनघुषोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः। उपविश्यासने युज्ञात् योगमात्म्य उपविश्यासने युज्ञात् योगमात्मविशुद्धये। समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः। सम्प्रेक्ष्य नासिकाग्रं दिशश्चानवलोकयन्। प्रशान्तात्मा विगतभिः ब्रह्मचारीं वृते स्थितः। मनः संयम्य मच्चित्तः युक्त आसीत मत्परः। युज्यन्नेवं सदात्मानं योगी नियतमानसः। शान्तिं निर्वाणपरमां मत्समस्तामधिगच्छति। नाप्यस्नतस्तु योगोऽस्ति न चैकान्तमनस्नतः न चापि स्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा। यदा यथा दीपो निवातस्ततः निवातस्थः नेङ्गते शोभमा स्मृता योगिनो यत चित्तस्य युज्यतो योगमात्मनः। यत्रोपरमते चित्तं निरुक्तं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति। सुखमात्यन्तिकै यत्तद्बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र चैवायं स्थितश्चलति तत्त्वतः। यल्लब्ध्वा चावल्लाभं मन्यते नाधिकन्ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते। तौ विद्या दुःखसंयोग वियोग संजितं स निश्चयेन योक्तव्यो योक्तव्यः योगो निर्विण्ण चेतसा। संकल्प प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समं ततः। शनिश्चनैरुपरमे बुद्ध्या धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत्। यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् मन्येव वशन्नयेत्। प्रशान्तमनसमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं। युज्यन्देवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शं अद्यन्तं सुखमश्नुते। सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। सर्वभूतस्थितै यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। आत्मौपं येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि सञ्चलत्वा स्थिरां सञ्चलं हि मनः कृष्ण भ्रमाधिमबलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते। असंयदात्मना योगः दुष्प्रापयिति मे मतिः वश्यात्मना तु यतथा शक्यो वाप्तुमुपायतः। अर्जुन उवाच अयति श्रद्धयो भेदः योगच्चलितमानसः। अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति। कच्छिन्नो भयविप्रष्टः छिन्नाभ्रमिव नश्यति। छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाभागो विमूढो ब्रह्मणः पति। एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः। त्वधन्यः संशयस्यास्य छेत्ता न ह्युबध्यते। श्रीभगवानुवाच पार्थनैवेह नामुत्र विनाशस्तस्य विद्यते। न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृता लोकान् उषित्वा शाश्वती समाः। शुचीनां श्रीमतां गेहे योगपृष्ठो विजायते। अथवा योगिनामेव कुले भवति धीमतां। ये जब्धि दुर्लभतरं लोके जन्म यदीदृशं। तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं। यतते च ततो भूयः संसिद्धो कुरु नन्दन। पूर्वाभ्यासेन तेनैव क्रियते ह्यवसोऽपि सः। जिज्ञासुरवियोगस्य शब्दब्रह्मादिवर्तते। प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः। अनेक जन्म संसिद्धः ततो याति परां गतिम्। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मदोऽधिकः। कर्मिभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन। योगिनामपि सर्वेषां मद्गतेनान्तरात्मना। श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। सर्वं श्रीकृष्णार्पणमस्तु।